श्रीगुरुभ्यो नमः। श्रीभवानी शंकराय नमः। ओं सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लंबोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि यः पठेत् सुमयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे शुभकार्येषु विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं यस्सुरैस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। तदेव लग्नं सुदिनं त्वदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते ध्येयं स्मरामि। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानि त्रिमतिर्मम। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। ओं श्रीलक्ष्मीनारायणाभ्यां नमः। ओं ब्रह्मा सरस्वतीभ्यां नमः। ओं उमामहेश्वराभ्यां नमः। ओं शचीपुरन्दराभ्यां नमः। ओं मातापितृभ्यां नमः। ओं इष्टदेवताभ्यो नमः। ओं गुरुदेवताभ्यो नमः। ओं ग्रामदेवताभ्यो नमः। ओं सर्वेभ्यो देवेभ्यो नमः। ब्राह्मणेभ्यो नमः। शुभं शोभनमस्तु। वन्दे हरं मर्दशूलकपालहस्तं साभीतिमद्रिसुतयोज्ज्वलदेहकान्त्या वामोरुपीठगतया निजवामहस्त न्यस्तारुणोत्पलयुजा परिरब्धदेहं केयूराङ्गदहारकङ्कणधरं कर्णोल्लसत्कुण्डलं लोकोत्पत्तिविनाशपालनकरं वन्दे क्रान्तिं भजे। परिज्ञानाश्रम श्रीगुरुशङ्कर परिज्ञानाश्रम शङ्कर सद्गुरु केशव वामन कृष्ण पाण्डुरङ्ग आनन्द परिज्ञानगुरु सद्यो जात शङ्कराश्रम सद्गुरु। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सफलावाप्तिर्भवेज्जन्मनि जन्मनि। श्री स्वामी सद्गुरुनाथ श्री भवानी शंकर श्री भुवनेश्वरी श्री महागणपती समस्त गुरुंगेल चरणांतू समस्त समाजावतीने परमपूज्य स्वाम्यांगेलतर्फेने तहीच आम्ही सर्व वैदिक इत्यादी सर्वांगेलतर्फेने तुझं सानिध्यान कर प्रार्थना कर माळी आज यांनी फाय अष्टबंध प्रतिष्ठेचे कार्यांग आम्ही आज सुरू करत असते। आता सकाळी गुरुगणपती पूजा स्वस्ती पुण्य आवाचन मातृका पूजा देवनांदी समाराधन हे सर्व कोण घेऊन स्थितिक्रमाने कलाभिवृद्धीचे होम इत्यादिक संबंध पाहिलं सकाळी कोण कलाभिषेक तदनंतर संजय संहार क्रमाने मुख्य जाऊन सर्व कला संकोचाचे कार्यक्रम इत्यादी करतात। तत्संबंध पाहून हवन इत्यादी पुरा जाऊन फाय सकाळी बंधशुद्धी होम तदनंतर प्रतिष्ठेचे कार्यांग संबंध पाहून सर्व कार्य इत्यादी कोंगेन की सन्निधीन तो अष्टबंध जीर्ण जल्लस तज मरुपूर्ण इत्यादि कोंगेन तदनंतर अभिषेक इत्यादि सर्व कार्य तुगल अनुमति घेऊन अनुग्रह घेऊन आम करता हती। निमित्ताने मुख्य जाऊन पूर्ण सानिध्य कलाभिवृद्धी तुझे प्राप्त जाऊंगेन पूर्ण कला सानिध्याने प्रसन्नतेने समस्त समाजावैरी परमपूज्य स्वामींचेरी तुगल पूर्ण कृपादिष्ट इत्यादि दवन सर्व समाजाच्या विषयांतू सर्व बरेपण जाऊन का उत्तरोत्तर सर्व विषयां बरेपण जायश संपूर्ण कृपादिष्टी दवर का तहीच आज दिवसांतू तुगल इद्रारेशील तसले अश्वत्थ कट्टे तका बरे रीतीर वाटका इत्यादी मळखत्र जाऊन घेऊन ताजे थोडे रीतीचे घेल्ले इत्यादी खंडयता आसती। नंतर ताजे पूर्ण प्रमाणाचे वाडपाक सर्व थराचे अनुग्रह अनुकूलता इत्यादी प्राप्त करून दिवंका म्हणून तहीची खंडील खंजकी एक सान प्रमाणात दोष असं त्यामुळे खंचे रीतीर वादक इत्यादी जानातील रक्षण दवर का म्हणून तो लगी आम्ही सर्व मिळून प्रार्थना करता असती त्या प्रकार चलोन दीच। वाच मंजनयंत देवास्ता विश्वरूपा पशवो वदन्ते
सा नो मन्त्रेषु मूर्धं दुहानां गस्मानोपसुष्टुदयितो संसृष्टन्धनामुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्युः हृदयेषु शत्रावः पराजितासो अपनिलयन्ताम् असुरो दधातु न स्वस्ति द्यावा पृथिवी सोचेतुना स्वस्तये वायुमुपब्रवामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वागणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः ओम कर्मणा धनेन त्यागेन क्रियमृतत्वमानुषो परेण नात्मने अन्वहायां विभ्राजते चन्द्रतयो विशन्ते रेणाद्वैज्ञानसमिश्चितार्था सन्न्यासयोगागते शुद्धसत्त्वाः तेन ब्रह्मलोके त्वरानन्तराले परान्तरात्रिमुच्यन्ते सर्वे तदहं विपापं परमेश्वरो पुण्डरीकं पुरमध्यसर्गस्थं तत्राविरहं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यं यो वेदान्तोऽसरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरीनस्यैव परः स महेश्वरः एको बहुनामसि मन्यवीडितो विषं विषयुधये संशेषाधि अक्रोत्तरुक्त्वया युजामयं द्युमन्दं घोषं विजयाय कुर्महे विजयेशकृतीन्द्र इवानवप्रोभो मन्यो अधिपा भवेह प्रियन्ते नाम सहुरे गृणीमसि तमुत्संयता बभूथ आभूत्या सहजा वज्रसायकसहो विभर्षभिभूत उत्तारं कृत्वा नो मन्यो सह मेद्येधि महाधनस्य पुरुहूत संसृजे संसृष्ठन्धनमुभयो समाकृतमस्मभ्यो दत्तां वरुणश्च मन्युः ध्येयं दधा नारद येषु शत्रावः पराजितासो अपनिलयन्ताम् ॐ वृषभम्मा समानानां सपत्नानां विषासहिं अन्तारं शत्रूणां कृधि विराजं गोपदीर्घमाम् ॐ तीक्ष्णशृङ्गाय विद्महे वेदपादाय धीमहि तन्नो वृषः प्रचोदयात् ऋषभेश्वराय नमः सर्वोपचारार्थे गन्धाक्षतपत्रपुष्पाणि समर्पयामि ओमापादानभस्थलान्तभुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत् पूर्णेन्दुमां तामृतैः ॐ नमस्ते रुद्रमन्यम उतोत विषभे नमः नमस्ते अस्तु धन्मने बाहुभ्याम् उदते नमः या दैषु शिवतमा शिवं बभूवते धनुः शिवार्षरव्याया तपतया नो रुद्रं मृडया या ते रुद्रशिवा तनूरघोरा पापगाशिनी
दयानस्तनुमाशन्तमया गिरिशन्ताभिजागशी यामिषं गिरिशन्तहस्ते विभर्षस्तमे शिवां गिरित्रतां कुरु माहि गोसे पुरुषं जगद शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगो सुमना असद अध्यवोचदधिभक्ता प्रथमो दैवीयो भिषक अहेगश्च सर्वान् जम्भयन् सर्वाश्चयातु धान्यः असव्यस्ताम्रो अरुण उत बभ्रस्सु मङ्गलः ये चैमागो रुद्रा अभितो दिक्षु श्रिताः सहस्र सोमैषागो पीडयेमहि असव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नुतहार्यः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिगाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय द्विषीमते पथीनां पतये नमो नमो बभृषाय विव्याधिरेन्नानां पतये नमो नमो हरिकेशायोपवीतने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ददामिने क्षेत्राणां पतये नमो नमः सूताय हन्द्याय मनानां पतये नमो नमः भद्रणे माणिजाय लक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय गृन्दयते यथापते सत्त्वनां पतये नमः निशङ्गिणनिषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो यचेरवे परिचरायारण्यानां पतये नमो नमः सर्गामिभ्यो विघागुंसद्भ्यो उष्णतां पतये नमो नमो असिमद्भ्यो नक्तञ्जरद्भ्यः प्रक्रन्तानां पतये नमो नमः उष्णेशिने गिरिचराय कुरुञ्चानां पतये नमो नमः विश्वमद्भ्यो धन्माविभ्यश्च वो नमो नमः आतन्मानेभ्यः प्रजदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः स्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो नमः। ॐ नमः व्याधिनेभ्यो विद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रगुंहतेभ्यश्च वो नमो नमो ग्रत्सेभ्यो ग्रत्सपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यः मृगयुभ्यश्च वो नमो नमः शिवभ्यश्वपतिभ्यश्च वो नमः। ॐ नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च वियुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरीशाय च शिवभिष्टाय च ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च मगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च ॐ नमो दुन्दुभ्याय च हनन्याय च नमो धृष्टवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चैषुधिमते च नमस्तीक्ष्णेशवे चायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च लिप्याय च
नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्दाय च नमो वात्याय च रेश्मयाय च नमो मास्तम्याय च मास्तुमाय च ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाभ्याय च नमः शष्पयाय च फेन्द्याय च नमस्तिकत्याय च प्रबाह्याय च ॐ नमः हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गैह्याय च नमः काट्याय च गौभरेष्ठाय च परिणो रुद्रस्य हेतुर्नक्तपरित्रेषस्य दुर्मद्रघायोः अवस्थिरामघवद्भ्यस्तनुष्व मीढभस्तोकाय तनयाय मुदय ईढुष्टमशिवतमः शिवोनः सुमना भव परमे वृक्ष आयुधं निधाय वृत्तिमसानाचरपिनाकं बिभ्रदागहि विकीर्तविलोहित नमस्ते अस्तु भगवः सहस्राणि सहस्रशोये रुद्राभिभूम्याम् एषागो सहस्रयोजने धर्माणि तन्मसि अस्मिन्महत्यर्णमे तरिक्षे भवाधि नीलग्रीवाश्रिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवाश्रिकण्ठा शिवगौ रुद्रा उपश्रिताः सद्योजातं प्रपद्यामि सद्योजातागवै नमो नमः भवे भवेनादिभवे भवः समां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः फलविकरणाय नमो फलविकरणाय नमो बलाय नमो बलप्रवधनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ॐ नमो हिरण्यवाय हिरण्यवर्णाय हिरण्यरूपाय हिरण्यकवये विरावय उमावये गुरुवदये नमो नमः सर्वभूतकल्पनकृत्वापुरुषकृष्णपिङ्गल पूर्ववेदं विरूपाक्षं विश्वरूपाय वै नमो नमः विश्वभूतं भवनं चित्रं बहुधा जायमानं जयत सर्वो अग्ना विष्णो सजोषसे मा वर्धन्तु आङ्गिरः युम्नेर्वाजयभिरागतम् वाजस्तमे प्रसवस्तमे प्रगतिस्तमे प्रसिद्धिस्तमे भीतिस्तमे क्रतुस्तमे स्वरस्तमे शोकस्तमे श्रावस्तमे श्रुतिस्तमे ज्योतिस्तमे सुवस्तमे प्राणस्तमे पानः
समे व्यानस्तमे सुस्तमे चित्तञ्च मे वाक्च मे मनस्तमे चक्षुष्टमे श्रोत्रञ्च मे दक्षस्तमे बलञ्च ओजस्तमे समस्तम आयुस्तमे जरा च आत्मा च मे तनूस्तमे शर्म च मे वर्म च मे इन्द्रियाणि च मे स्थानि च मे परोगोषि च मे शरीराणि च मे ॐ ज्येष्ठं च माधिपत्यं च मे मन्यश्च मे भावस्तमे मस्तमे भस्तमे हेमा च मे महिमा च मे परिमा च मे प्रतिमा च मे भस्मा च मे राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे दिशिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुखं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे कृप्तं च मे कृप्तिश्च मे मतिश्च मे सुमतिश्च मे ॐ सञ्च मे वयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे गन्धा च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च ऋषिश्च मे वृष्टिश्च मे चैत्रं च औद्भिद्यं च मे रयश्च मे रागश्च मे पुष्टं च मे पुष्टिश्च मे विभुर मे प्रभुत मे बहुत मे भूयश्च मे पूर्णञ्च मे पूर्णतरं च मे क्षितिश्च मे भूयवास मे नञ्च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे आशाश्च मे तिलाश्च मे मुद्वाश्च मे खल्वाश्च मे गोधूमाश्च मे असुराश्च मे प्रियङ्गमश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे ओमश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखलाश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीसञ्च मे त्रिपुश्च मे श्यामञ्च मे लोहञ्च मे स्निग्ध महावश्च मे वीरुधश्च महोषधयश्च मे कृष्णवच्यञ्च हे कृष्णवच्यञ्च मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे विद्धिश्च मे भूतञ्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च महेमश्च इतिश्च मे गतिश्च मे ॐ अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च अघोषश्च मे रश्मिश्च मे दाताभ्यश्च मे अधिपतिश्च वाघोषश्च मे अन्तर्यामश्च म इन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थीत महाग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुतुग्रहाश्च हेतिरायाश्च मे यागश्च मे वैश्वदेवश्च मे मरुत्वतियाश्च मे माहेन्द्रश्च म आदित्यश्च सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पार्थिवतश्च मे मार्योधनश्च मे प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां ॐ एका च मे विश्वश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुष्षष्ट मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वादश
षट्त्रिगोषट्चमे षट्त्रिगोषट्चमे चत्वारिगोषट्चमे चतुश्चत्वारिगोषट्चमे अष्टाचत्वारिगोषट्चमे वादस्तप्रसवस्त अभिजश्च कृतश्च सुवश्च मूढाचविष्टेश्चाद्यायनश्चाद्यश्च भुवनश्च भुवनश्चाधिपतिश्च ओमिरादेवभूर्मर्यजनीर्बृहस्पतिरुक्थापदानि समोऽसि षद्विश्वे देवासो उक्तवाच पृथिवीमातर्मामानिमोऽसि मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमद्या सरोषुश्रुषेण्या मनुष्येभ्यस्तं मा देवा अवन्तो शोभाये पितरो नमनन्तो नमो रुद्रेभ्यः शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूम्यो विश्वतो प्रकाशाङ्गुलम् पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानो यदन्येनाधिरोहति एतावानस्य महिमातो ध्यायां स पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतो दिवे त्रिपादोर्ध्वोदयपुरुषः पादोऽस्येहाभावत्पुनः ततो विश्वं व्याक्रामत्साशनानशने अभि तस्मात् विराडः जायत विराजो अधिपुरुषः स जातो अत्यारिश्च तपश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीराज्यं ग्रीष्म इद्म शरद्धविः तैयज्ञं बर्हिषि प्रोक्षं पुरुषं जातमाकृतः तेन देवायजन्त साध्यारसायस्तये तस्माद्यज्ञात् सर्वभूतसम्भृतं बृहदाज्यं पशून्तांस्तग्रे वायव्यानारण्यान् ग्राम्याश्रये तस्माद्यज्ञात् सर्वभूतरजः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मादजायत तस्मादश्वाजायत एकेचो भयादातः कामो हजज्ञिरे तस्माज्जातावयाः यत्पुरुषं यदधुष्टविधाय कल्पयन् मुखग्विमस्य गौबाहु गावोरुपादा उच्यते ब्राह्मणोऽस्य मुखामासीत् बाहुराजन्यः कृतः ऊरो तदस्य यद्वैश्या पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षो सूर्यो अजायत मुखादिन्द्रश्चानिश्च प्राणाद् वायुरजायत नाभ्यासीदन्तरिक्षं शीर्षोऽद्यो समवर्तत पद्भ्यां भूमिर्निशश्रोत्रात्मा लोकामकल्पयन् सप्तास्यासन् परिभयस्त्रिसप्तसमिधः कृताः देवा यद्यत्यन्तन्वानाबध्नन् पुरुषं पशुम् यज्ञेन यज्ञमागजन्त देवास्तानि धर्माणि प्रथमाज्ञासन् देहनागमो महिमानः सदन्त यत्र पूर्वे साध्या सन्ति देवाः ओमतो देवा वन्द्वनो यतो विष्णुर्चक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समो
पृथिवीव चक्षुरादातम् तद्विप्रासो विपन्यवो जाग्रवांसस्समिन्दरे तृतीयो भ्राता घृतकोशो अस्यात्रा पश्यं विश्वयो सप्तपुत्रम् स्वादिष्टया मदिष्टया पवासनो वधारय इन्द्राय पादावे सुतः सोमः पुराणो अश्वति सहस्राधारो अत्याविः वायोरिन्द्रासनिष्कृतम् अभिदेवाभयास्याः इन्वन्ति शूरमुस्रायस्वसारो रामयस्वनो महामिन्दो महीयुवाः आमानं परं ब्रह्मा ये पठन्ति मनीषिणः सप्तदत्मभवेत्त्रिपुरोधनाढ्यो वेदपारगः दशोत्तराण्कृतां सैव वावमानीशतानीशत एतद्योहञ्चपे मन्द्रो घोरमृत्युभयं हरे आनो भद्रास्मितो यन्तो शिवतो दभासो अपारीदास उद्भिदाः देवानो यथा सदमिन्द्रजे असन्नप्रायो रक्षितारो दिवे दिवे आंसस्सो विषद्वसो रन्तरिक्षसद्घोरावेटिषदते निर्दुरोणसद ऋषद्वरसद्रोतसद्भ्यो मसदब्जा गोजारतजाद्रिजारतम् ॐ हिरण्यवर्णां हरिणीं सुवर्णारजतस्रजा चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वाराधमद्यां हस्तिनादप्रबोधिनीं श्रियो देवीमुपाभये श्रीर्मा देवीर्जोषताम् आंसोऽस्मिनां हिरण्यप्राकारामार्द्रां ज्वलन्तीं भक्तां तर्पयन्तीम् अग्ने स्थितां पद्मवर्णां तामिहोपाभये श्रियो चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियो लोके देवजोषामुदारान् तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां प्रणोमि आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नोदन्तु मायान्तरायाश्च माया लक्ष्मीः उपैतु मां देव सकः कीर्तिस्तमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां देशामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाणि निर्णुतमे गृह गन्धद्वारान्दुरादर्शा नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपाभये श्रियो मनः सक्काममाकोतिं वादः सत्यमश्रीमहे पशूनां रूपमन्नस्य मयि श्रीशयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियो वासयामे कुले मातरो पद्ममालिनी आर्द्रां करणीं यष्टिं सुवर्णां हेममालिनी सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभो तं गावो दास्योश्वान्विन्देजं पुरुषानहम् पद्मानने पद्मिनि पद्मपत्रे पद्मप्रिये पद्मदलायकाक्षी विश्वप्रिये विश्वमनोनकूले त्वत्पादपद्मं मयि सन्निधत्स्व पद्मानने पद्म ऊरो
पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी यतसौख्यं लभाम्यहम् धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्विना वैनादेय सोमो विवतुरुद्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः सरसिजनिलये सरोजहस्ते धवलधरां शुभगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् आनन्दकर्दमश्रीता शिक्लीता इव विश्रोदः कृषयश्रियपुत्रांश्च श्रीदेवीर्देवता चन्द्राभां श्रियमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसङ्काशां श्रियं लक्ष्मीमुपास्महे श्रीवर्चस्वमायुष्यमारोग्यमाभिभाच्छुवमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ऋणं रोगश्च दारिद्र्यं पापक्षुदपमृत्यवः भगं शोकमनस्तापं नश्यन्तु मम सर्वदा वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः बलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतरमणाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर् ब्रह्मणोऽधिपतिर् ब्रह्मा शिवो मे अस्तु सदा शिवो तद्रुद्राय प्रचेदसे मीढुष्टमाय तव्यसे मोचे वसन्तामौरधे यथा नो अदितिः करत्मश्वैन्द्रभ्यो यथा गवेत् यथा तोकाय रुद्रियम् यथा नो मित्रो वरुणो यथा रुद्रश्चिकेतति यथा विश्वे सजोषसः गाथपतिं मेधपतिं रुद्रं जलाशभेषजं तच्छयोस्तुं नमीमहे यः शुक्र एव सूर्यो हिरण्यमिव रोचते श्रेष्ठो देवानां वसुः शन्नः करतर्यवते सुगं मेषाय मेष्ये रभ्यो नारेभ्यो भगवे अस्मे सोमश्रियमधिरिधेः शतस्य नृणां महिश्रवस्तु विद्रम्णं मानः सोमपरिमाधो मारातयोर्जुहुरन्द आना इन्दो वाजे भवज यास्ते प्रजामृतस्य परस्मिन् धामन्नृतस्य मूर्धानाभा सोमवेन आभूषन्ति सोमवेदः ॐ युवं वस्त्राणि पीबसावसाथे युवोरच्छेद्रामन्द मोहसर्गाः अवातिरतमन्रोतानि विश्वारुतेन मित्रावरुणा सचेथे वस्त्रयुग्मं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यस्सहजं पुरस्तात् आयुष्यमग्रियं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलवस्तु तेजाः उपवीतं समर्पयामि ओं गन्धद्वारान्तुराधर्षां नित्यपुष्टां करेषिणीं ईश्वरीं सर्वभूतानां तामिहोपभये श्रियं श्रीगन्धं समर्पयामि अर्चत प्रार्चत प्रियमेधासोऽर्चत
अर्चन्दुपुत्रका पुरन्दृष्टमर्चिता कक्षदान् समर्पयामि सेवन्तिका बकुलचम्पकपाटलाब्जैः पुन्नागजाज्यकरवेररसादपुष्पैः बिल्वप्रमाण तुलसीदलमालिकाभिः त्वां पूजयामि जगदीश्वर मे प्रसीद तथा विनतानि पत्रपुष्पाणि समर्पयामि महादेवाय नमः महेश्वराय नमः शंकराय नमः वृषभध्वजाय नमः कृत्तिवाससे नमः कामाङ्गनाशनाय नमः देवदेवाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः श्रीरुद्राय नमः शिवाय नमः इति द्वादशनामपूजां समर्पयामि ओम् पराय नमः धूपं वनस्पतिरसो धूपो गन्धाढ्यो गन्ध उत्तमः आघ्रेयस्त्रवदेवानां धूपोऽयं प्रतिगृह्यतां भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकाद्घोरा दीपज्योतिर्नमोऽस्तुते दीपं दर्शयामि मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वेर्नस्तन्वोषधे मधुनक्तानुदोषसो मधुमत्वादेव प्रजाः मधुद्यौरस्विनः पिता मधुमान्नो वनस्पतिर्मधुमागोस्तु सूर्याः माध्वैर्गावो भवन्तु नः स्वादुः पावस्वदिव्याय जन्माने स्वादुरिन्द्राय सुहवेतुनाम्ने स्वादुरमित्राय वरुणाय वायवे बृहस्पताय मधुमामदाभ्यः स्वादोराभक्षवया सुस्वमेधा स्वाध्यो वरिवो मित्ररस्य विश्वेन्देवा उतमर्त्या सोमधो ब्रवन्तो अभिषञ्चरन्ति चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखादिन्द्राश्चाग्निश्च प्राणाद्वायुरजायत ओम श्री जात श्री आंजनेयाय श्रियं वयो चरित्रभ्यो दधाति श्रियंबसानामृतत्वमा यन्भवन्ति सत्यास्सामिथामिथद्रौ श्रिय एवैनं तश्रियामा दधाति सन्ततं रजा वषट्कृत्यं सन्तत्यै सन्धीयते प्रजया पशुभ्रिय एवं मेधा ध्रुवाद्यौ ध्रुवा पृथिवी ध्रुवा सः पर्वतायिने ध्रुवं विश्वमिदञ्जग ध्रुवो राजा विषामयं ध्रुवन्ते राजा वरुणो ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवं ध्रुवेण अभिषाभिसोमं प्रशामसि अथो तैन्द्रः केवलेभिषो परिहृतस्करत नमो महद्भ्यो नमोर्भकेभ्यो नमो युवाभ्यो नमः आश्रेभ्यः यजामदेवानि देशकर्मा ममाज्याय सस्यं समावृक्ष्य देवाः ॐ यो नः पिता जनितायो विधाता धामा यो देवानां नामधायक एव तं सम्पृष्टं भुवनायत्यन्या विश्वतश्चक्षुर्द विश्वतो मुखो विश्वतो बाहुर्द विश्वतः पान् सम्बाहुभ्यां या वा भूमे जनयन् देवैकाः राजाधिराजाय प्रसह्य साहिने नमो वयं मयि श्रवणाय कुर्महे समय कामान् कामकामाय मह्यं कामेश्वरो मयि श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः पर्याप्त्यानन्दराजाय सर्वस्थोमोतिरात्र उत्तममहर्भवते सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयते स्वस्ति साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयो समन्तपर्याये स्यात् सार्वभौमसार्वायुषान्ताधात् परार्धात् पृथिव्यै समुद्रपर्यन्ताया एकराणिते कदप्येष्णोभिगीतो मरुतः प्रवेशारो संग्रहे आवीक्षितस्य कामप्रेर्विश्वे देवास्तभासदैति
संसृष्ठन्धनमुभयो समागृतमस्मभ्यो दत्तां वरुणश्च मन्युः भिन्नधा नारद येषु शत्रावः पराजितासो कपनिरयन्तां तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वस्ति मन्त्रार्था सत्या सन्तो ऋतुसागरपर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु राजाधानिको भवतु सर्वे जनाः सुखिनो भवन्तु विश्वात्मक श्री गुरुभवानी शङ्कराय नमः वेदोक्त मन्त्रपुष्पाञ्जलिं समर्पयामि ॐ यस्ते मन्यो वेदद्वज्रसायक सह ओजः पुष्यति विश्वामानुषग साह्यामदा समार्यन्त्वया युजा सहस्कृतेन सहसा सहस्वदा मन्युरिन्द्रो मन्युरेवा स देवो मन्युर्होता रोणो जातवेदा मन्यो विष ईळते मानुषीर्या पाहि नो मन्यो तपसा सजोषाः अभिः मन्यो तपसस्तवीयान् तपसा युजा विजाहि शत्रु मन्यो वज्रिन्नभिमामावमृत्स्वहना वदस्यो उतवोऽध्यापेः अभिप्रेहि दक्षिणतो भाव मेधा वृत्राणि जङ्घरामभूरि विजेश कृतीन्द्रायमानमब्रभो अस्माको मन्यो अभिमाभावेह प्रियन्ते नाम सहुरे गृणीमसि तमत्संयदा बभूद आभूत्या सहजावज्रसायकसहो बिभर्ष विभूत उत्तरं कृत्वा नो मन्यो सह वेद्येऽधिमः धनस्य पुरुहूत संसृति संसृष्टन्धनमुभयो समागृतमस्मभ्यो दत्तां वरुणश्च मन्यः धियं दधानाहृदाये निरत्रमः पराजितासो अपनिलायन्तान् भिर्वसुभिस्तराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो वावीभिर्न्यहं राज्ञी अहमश्विनो अहं सोमाहनसो विभर्न्यहं दष्टारमुदभूषणं भगो अहं ददामिन्द्रवीणं हविष्मदे सुप्राव्ये यज अहं राष्ट्री संगमनी वसूनां दिगिलुषी प्रथमा यज्ञानां तामा देवाव्यदधुः पुरुत्रा भूरिस्थात्रां भूर्याः वेशयन्ति मया सोऽन्नामत्यो विपश्य यः प्राणीति शृणोति युक्तम् अमन्तवो मान्तौपश्यन्ति श्रुतिश्रुतश्रुतिवन्दे वदामि अहमेव स्वयमिदं वदामि दृष्टं देवेभिः ऋतमानुषेभिः यं कामयेतं तमुग्रं क्रोणोमि तं ब्रह्मणं तं ऋषिं सोमेधा अहं रुद्राय धनुरातनोमि ब्रह्मद्विषेशरवे हन्तवाहु अहं जनाय समदं गृणोम्यहन्यावाः पृथिवी आविवेश अहं सोवे पितरमस्य मूर्धन्नमयोनिरस्मा तस्य मुद्रे ततो वितिष्ठे भुवनान् विश्वोतामून्यामश्वणोपस्पृशामि अहमेव वाता इव प्रवाहाम्यारभवाण भुवनानि विश्वाः परो दिवा परगेना पृथिव्यै तामती महिना सम्बभूव बलित्था तद्वपूषे धायि दर्शतं देवस्य भर्गः सहसो यतो जनि
यदेमुपौहरते साधते मतिर्ऋतस्य धेना अनयन्त सस्रुताः प्रक्षोभपोः पितुमानित्य आशये द्वितीयमा सप्तशीवासु मातृषु शरीरे तस्माकं यूयं मर्ता सोऽभिपश्यथ अन्तरिक्षेण पतति विश्वा रूपा वचाकाशत मुनिर्देवस्य देवस्य सौकृत्याय सखाहितः वातस्याश्वो वायोः सखाथो देवेशीतो मुनिः उभौ समुद्रामाश्चे यस्रपूर्व उदापरः अप्सरसानां गन्धर्वाणां मृगाणां चरणे चरन् हस्ताभ्यां दश शाखाभ्यां युवा वाचः पुरोगवे अनामैर्नुभ्यां स्वादाभ्यां त्वोपसृषामसि ॐ न कर्मणा न प्रजया धनेन त्यागेनैके अपतत्वमानशुः परेण नाकं निहितं गुहायां विभ्राजते लज्जतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थ संन्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ते सर्वे दहरं विभावं परमेश्मभूतं यत्पुण्डरीकं पुरमध्यसङ्गस्थम् तत्रापि दहरं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः।